श्री गणेशाय नमः। अष्टादशोऽध्याय। ऋष्यवचु बंध मोक्ष स्वरूपम ही ब्रूहि सर्वार्थवेत्तम। श्रुतुवाच बंधम मोक्षम ततोपायम वक्ष्ये अहम शृणुतादिरात्। प्रकृत्याद्यष्टबन्धेन बद्धो जीवः स उच्यते। प्रकृत्यादष्टबन्धेन निर्मुक्तो मुक्त उच्यते। प्रकृत्यादिविषीकारो मोक्ष इति उच्यते। स्वतः बद्ध जीवस्तु निर्मुक्तो मुक्त जीवा सा कथ्यते। प्रकृत्यग्रे ततो बुद्धिर अहंकारो गुणात्मका। पंचतन्मात्रमित्येतत् प्रकृत्यादष्टकं विदुः। प्रकृत्यादष्टजो देहो देहिजं कर्म उच्यते। पुनश्च कर्मजो देहो जन्म कर्म पुनः पुनः। शरीरं त्रिविधं ज्ञेयं स्थूलं सूक्ष्मं च कारणं। स्थूलं व्यापारदं प्रोक्तं सूक्ष्म इंद्रिये भोगिदं। कारणं तो आत्मभोगार्थं जीव कर्मानुरूपतः। सुखं दुःखं पुण्य पापै कर्म भी फलमश्नुते। तस्माद्धि कर्म रज्वः ही बद्धो जीवः पुनः पुनः। शरीर त्रय कर्मभ्यां चक्रवद्भ्यां यते सदा। चक्र भ्रम निवृत्त्यर्थम चक्र कर्तारं मीडेत्। प्रकृत्यादि महाचक्रम प्रकृति परतः शिवः। चक्र कर्ता महेशो हि प्रकृति परतो यतः। जीवन पिबति वा बालो वमति अथ जलम यथा। शिवस्तथा प्रकृत्यादि वशीकृत्याधिष्ठति। सर्वं वशीकृतं यस्मात् तस्मात् शिव इति स्मृतः। शिव एव हि सर्वज्ञ परिपूर्णाश्च निष्क्रियः। सर्वज्ञता तृप्तिर्नादि बोधा स्वतंत्रता नित्यं लुप्त शक्तिः। अनंत शक्तिश्च महेश्वरस्य यत्मानैश्वर्यस्यम् एवति इत्येतद्। अतः शिव प्रसादेन प्रकृत्यादि वशं भवेत्। शिव प्रसाद लाभार्थम शिवम एव प्रपूजेत्। निःस्पृहस्य च पूर्णस्य तस्य पूजा कथं भवेत्। शिवोद्देश्य कृतं कर्म प्रसाद जनकं भवेत्। लिंगे बेरे भक्तजने शिवमुद्दिश्य पूजेत्। कायेन मनसा वाचा धनेनापि प्रपूजेत्। पूजयातु महेशो हि प्रकृता परमः शिवः। प्रसादं कुरुते सत्यं पूजकस्य विशेषता। शिव प्रसादात् कर्माद्यं क्रमेण स्ववशं भवेत्। कर्मारभ्य प्रकृत्यं तं यदा सर्वं वशं भवेत् तदा मुक्तः इति प्रोक्तः। स्व आत्मरामो विराजते। प्रसादात् परमेशस्य कर्मदेहो यदा वशि तदा वै शिवलोके तु वासा सालोक्यम् उच्यते। सामीप्यं यान्ति सांबस्य तत्मात्रे च वशं गते। तदा तु शिव सायुज्यम् आयुध्यै क्रियादिभिः। महाप्रसाद लाभे च बुद्धिश्चापि वशा भवेत्। बुद्धिस्तु कार्यं प्रकृतेस्तत् साष्टिरिति कथ्यते। पुनर्महाप्रसादेन प्रकृति वशमेष्यति। शिवस्य मानस्य ऐश्वर्यं तदा यत्नं भविष्यति। सार्वज्ञाद्यं शिवेश्वर्यं लब्ध्वा स्वात्मनि राजते। तत्सायुज्यमिति प्राहुर्वैरागमं परायणः। एवं क्रमेण मुक्तिः स्यात् लिंगादौ पूजया स्वतः। अतः शिव प्रसादार्थं क्रियाद्यै पूजयेत् शिवम्। शिव क्रिया शिव तपा शिव मंत्र जपा सदा। शिव ज्ञानम शिव ध्यानम उत्तरोत्तरम अभ्यसेत्। आसुतरे ताम्रते कालम नये द्वयी शिव चिंतया।
पद्मादिभिश्च कुसुमैश्च ये शिवम एष्यति। ऋषय ऊचु लिंगादौ शिव पूजाया विधानं ब्रूहि सुव्रत। सूत उवाच लिंगानां च क्रमं वक्षे यथावत् शृणुतः द्विजा। तदेव लिंगं प्रथमं प्रणवं सार्वकामिकम्। सूक्ष्म प्रणव स्वरूपं हि सूक्ष्म रूपं तु निष्कलम्। स्थूल लिंगं हि सकलं तत्पञ्चाक्षरम् उच्यते। तयो पूजा तपा प्रोक्तं साक्षात् मोक्षप्रदे उभे। पौरुष प्रकृति भूतानि लिंगानि सुबहूनि च तानि विस्तरतो वक्तुं शिवो वेत्ति न च परा। भुवि काराणि लिंगानि ज्ञातानि प्रवीमिव। स्वयंभू प्रथमं लिंगं बिन्दुलिंगं द्वितीयकं प्रतिष्ठं चरं च एव गुरुलिंगं तु पंचमम्। देवऋषि तपसा तुष्टः सान्निध्यार्थं तु तत्र वै। पृथिवी अंतर्गतः सर्वो बीजं वै नादरूपता। स्थावरांकुर वत् भूमिम् उद्दीप्य व्यक्त एव सा। स्वयंभूतं जातम् इति स्वयंभूरि इति तं विदुः। तत्लिंग पूजया ज्ञानं स्वयं ये प्रवर्धते। स्वर्ण रजतादौ वा पृथिव्यां स्थलिंदे अपि। स्वहस्तात् लिखितं लिंगं शुद्ध प्रणव मंत्रकम्। यंत्रलिंगं समालिख्यं प्रतिष्ठावानं चरेत्। बिन्दुनादमयं लिंगं स्थावरं जंगम च यत्। भावनामयम् एतद्धि शिवदृष्टं न संशयः। यत्र विश्वस्यते शंभुस्तत्र तस्मै फलप्रदा। स्वहस्तात् लिखते यन्त्रे स्थावरात् वरातावकृतिमे। आवहे पूजयेत शंभुं षोडशैः उपचारिकैः। स्वयमेवैश्वरमाप्नोति ज्ञानम् अभ्यासतो भवेत्। देवैश्च ऋषिभिश्चापि स्व आत्मसिद्ध्यर्थम् एवि। समन्त्रेण आत्महस्तेन कृतं यत् शुद्ध मंडले शुद्ध भावनया च एव स्थापितं लिंगमोत्तमम्। तत् लिंगं पौरुषं प्राहुः तत्प्रतिष्ठितम् उच्यते। तत् लिंगं पूजया नित्यं पौरुषैश्वर्यम् आप्नुयात्। महद्भि ब्राह्मणैश्चापि राजभिश्च महाधनैः शिल्पिना कल्पितं लिंगं मंत्रेण स्थापितं च यत्। प्रतिष्ठं प्राकृतं हि प्राकृतैः ऐश्वर्यैः भोगितम्। यदूर्जितं च नित्यं च तद्विधि पौरुषम् उच्यते। यत् दुर्लभम् अनित्यं च तद्धि प्राकृतम् उच्यते। लिंगं नाभिस्तथा जिह्वा नासाग्रं च शिखाक्रमात्। कट्यादिषु त्रिलोकेषु लिंगम् आद्यमृतकं चरम्। पर्वतं पौरुषं प्रोक्तं भूतलं प्राकृतं विदुः। वृक्षादि पौरुषं ज्ञेयं गुल्मादि प्राकृतं विदुः। शास्त्रिकं प्राकृतं ज्ञेयं शालिगोधूम पौरुषम्। ऐश्वर्यं पौरुषं विद्यातणिमा आध्यस्त सिद्धिं। स्त्री धनादि विषयं प्राकृतं राष्ट्रिकः। प्रथमं चरलिंगेषु रसलिंगं प्रकथ्यते। रसलिंगं ब्राह्मणानां सर्वाभीष्टप्रदं भवेत्। बाणलिंगं क्षत्रियाणां महाराज्यप्रदं शुभम्। स्वर्णलिंगं तु वैश्यानां महाधनपतित्वदम्। शिलालिंगं तु शूद्राणां महाराज्यप्रदं शुभम्। स्फाटिकं बाणलिंगं च सर्वेषां सर्वकामदम्। स्वय्या भावे अन्याद्यन्तु पूजायां न निषज्यते। स्त्रीणां तु पार्थिवं लिंगं सभ्रतानां विशेषतः। विद्वानां प्रवर्तानां स्फाटिकं परिकीर्तितम्। विद्वानां प्रवर्तानां रसलिंगं विशिष्यते। बाल्ये वा यौवने
वापि वार्धके वापि सुव्रता शुद्ध स्फटिक लिंगम तु स्त्रीणां तत्सर्वभोगदम् प्रवर्तानां पीठ पूजा सर्वाभीष्ट प्रदा भुवि पात्रेणैकं प्रवत्तस्तु सर्वपूजां समाचरेत् नैवेद्यं च अभिषेकान्ते शाल्यन्नेन समाचरेत् पूजान्ते स्थापयेत् लिंगं सम्पुटेषु पृथग्रहे कर पूजा निवृत्तानां स्वभोज्यं तु निवेशयेत् निवृत्तानां परं सूक्ष्मं लिंगम् एव विशेष्यते विभूत्याभ्यर्चनं कुर्यात् विभूतिं च निवेदयेत् पूजां कृत्वा तत्लिंगं शिरसा धारयेत् सदा विभूति स्त्री विद्या प्रोक्ता लोक वेद शिवाग्निभिः लोकाग्निजमतो भस्म द्रव्य शुद्ध्यर्थम् आवयेत् मृदारुला लोरूपाणां धान्यानां च तथैव च तिलादीनां च द्रव्याणां वस्त्रादीनां तथैव च तथा परिवेशितानां च भस्मना शुद्धिरिष्यते स्वादिभिः दूषितानां च भस्मना शुद्धिरिष्यते सजलं निर्जलं भस्म यथा योग्यं तु योजयेत् वेदेऽग्निद्रवं तथा भस्म तत्कर्मान्तेषु धारयेत् मंत्रेण क्रियया जन्यं कर्माग्नौ भस्मरूपधृक् तत्भस्म धारणात् कर्म स्व आत्मन्यारोपितं भवेत् अघोरेण आत्ममन्त्रेण बिल्वकाष्ठं प्रदायेत् शिवाग्निरिति सम्प्रोक्तस्तेन दग्धं शिवाग्निजं कपिला गोमयं पूर्वं केवलं गव्यमेव वा शम्यश्वत्थपलाशान् वा वटारवद् बिल्वकान् शिवाग्निना दयेत् शुद्धं तद्वै भस्म शिवाग्निजम् दर्भाग्नौ वादयेत् काष्ठं शिवमन्त्रं समुच्चरन् सम्यक् संशोध्य वस्त्रेण नवकुम्भे निदापयेत् दीप्त्यर्थं तत्तु संग्राह्यं मान्यते पूज्यते अपि च भस्म शब्दार्थं भस्त शब्दार्थ एवं शिवा पूर्व तथा करोत् यथा स्वाविषे राजा सारं गृहाति यत्करम् यथा मनुष्यः सस्यादीन् दग्ध्वा सारं भजन्ति वै यथा हि जाठाग्नैश्च भक्ष्यादीन् विविधान् बहून् दग्ध्वा सारतरं सारात् स्वदेहं परिपुष्यति तथा प्रपञ्चकर्तापि सा शिवा परमेश्वरा स्वाधिष्ठे प्रपञ्चस्य दग्ध्वा सारं गृहीतवान् दग्ध्वा प्रपञ्चं तद्भस्म स्वात्म अन्योरोपयेत् शिवा उद्धूलनस्य व्याजेन जगत्सारं गृहीतवान् स्वरथं स्थापयामास स्वकीये हि शरीरके केशम् आकाशसारेण वायुसारेण वै मुखम् हृदयं च अग्निसारेण त्वपां सारेण वै कटिं जानुं च निसारेण तद्वत् सर्वं तद् अङ्गकम् ब्रह्मा विष्णोश्च रुद्राणां सारं च एव सपुण्डकम् तथा तिलकरूपेण ललाटान्ते महेश्वरा भूवृद्धया सर्वम् एतद्धि मन्यते स्वयम् इति असौ प्रपञ्चसार सर्वस्वम् अनेनैव वशीकृतम् तस्मादस्य वशीकर्ता नान्यस्तु सा शिवा स्मृता यथा सर्वमृगाणां च हिंसको मृगहिंसकः अस्य हिंसा मृगो न आस्ति तस्मात् सिंह इति ऋतः शं नित्यं सुखमान् अनन्नम् इकारः पुरुषः स्मृता वकारः शक्ति अमृतं मेलनं शिवा उच्यते शिव उच्यते तस्मात् देवं स्वम् आत्मनं शिवं कृत्वा अर्चेत् शिवम् तस्मात् उद्धूलनं पूर्वं त्रिपुण्डं धारयेत् परम् पूजा काले हि सजलं शुद्ध्यर्थं निर्जलं भवेत् दिवा वा यदि वा रात्रौ
नारीवाच नरोऽपि वा पूजार्थं सजलं भस्म त्रिपुण्ड्रेण धारे त्रिपुण्ड्रं सजलं भस्म कृत्वा पूजां करोति यः शिव पूजा फलं साङ्गं तस्यैव सुनिश्चितं भस्म वै शिव मन्त्रेण धृत्वा ह्यात्माश्रमी भवेत् शिवाश्रमीति सम्प्रोक्ता शिव एक परमो यतः शिवव्रतैकनिष्ठस्य न शोचं न च सूत्रकम् ललाटे अग्रे स्थितं भस्म तिलकं धारयेन् मृदा स्वहस्तात् गुरुहस्तात् वा शिवभक्तस्य लक्षणम् गुणान् रुन्धा इति प्रोक्तो गुरुशब्दस्य विग्रहः सविकारान् राजसादि गुणान् रुन्धे व्यपोहति गुणातीता परशिवो गुरुरूपं समाश्रिता गुणत्रयं व्यपाग्रे शिवं बोधयतीति सा विश्वस्तानां तु शिष्याणां गुरुरित्यभिधीयते तस्मात् गुरुशरीरं तु गुरुलिङ्गं भवेत् बुधः गुरुलिङ्गस्य पूजा तु गुरुशुश्रूषणं भवेत् श्रुतं करोति शुश्रूषा कायेन मनसा गिरा उक्तं यद् गुरुणा पूर्वं शक्यं वा शक्यमेव वा करोति एव हि पूतात्मा प्राणे अपि धने अपि तस्माद् वै शासने योग्या शिष्येत्यभिधीयते शरीराध्यात्मकं सर्वं गुरोर्दत्त्वा सुशिष्यकाः अग्रपाकं निवेद्याग्रे भुज्यात् गुरुवनुज्ञया शिवं शिष्यपुत्र इति प्रोक्ता सदा शिष्यत्वयोगता जिह्वालिङ्गान् मत्र शुक्रं कर्णयोनौ निशिच्य वै जाताः पुत्रो मंत्रपुत्रः पितरं पूजयेत् गुरुं निमज्जयति पुत्रं वै संसारे जनकः पिता संतारयति संसारात् गुरु वै बोधकः पिता उभयो अंतरं ज्ञात्वा पितरं गुरुम् अर्चयेत् संघाशुश्रूयश्यापि धनाद्यै स्व आदतैः गुरुं पादादिकेशपर्यन्तं लिङ्गानि अङ्गानि यत् गुरु धन्यरूपै पादुकाद्यै पादसङ्ग्रहणादिभिः स्नान अभिषेके नैवेद्य भोजनैश्च पूजयेत् गुरु पूजा स्यात् शिवस्य परमात्मनः गुरु सेवा तु यत् सर्वाम् आत्मशुद्धिकरी भवेत् गुरो शेषा शिवोत्शिष्ट जलम् अन्नादि निर्मितं शिष्याणां शिवभक्तानां ग्राह्यं भोज्यं भवेत् त्वजा गुरु अन्वज्ञा विरतं चोरवत्सकलं भवेत् गुरो अपि विशेषज्ञं यत्नात् गृहीत वै गुरुम् अज्ञानमोचनं साध्यं विशेषज्ञो हि मोचता आदौ च विघ्नशमनं कर्तव्यं कर्म पूर्त्यै निर्विघ्नेन कृतं साङ्गं कर्म वै सफलं भवेत् तस्मात् सकल कर्मादौ विघ्नेशं पूजयेत् बुधा सर्वबाधा निवृत्त्यर्थं सर्वान् देवान् यजेत् बुधा ज्वरादिग्निग्रन्थिरोगांश्च बाधाम् आध्यात्मिकी मता पिशाच जम्बुकादीनां बल्मीकाद्य उद्भवे तथा अकस्मात् देव गोदादि जन्तूनां पतने अपि च ग्रहे कच्छप सर्पस्त्री दुर्जनात् दर्शने अपि च रक्षनारी गवादीनां प्रसूति विषये अपि च भावी दुःखं समायाति तस्मात् भूतिका मता अमेध्याश्च निपाताश्च महामारी तथैव च ज्वरमारी विसूचिक्ष गोमारी च मसूरिका जन्मग्रह संकृत क्रांति ग्रह योगा स्वराशिकी दुःस्वप्न दर्शनाध्यश्च मता हि व्याधिदेविका स्वाचाण्डाल पतित स्पर्शत
अंतर्ग्रहे ग्रते एतदृशे समुत्पन्ने भावि दुःखस्य सूत्रके शांति यज्ञं तु मतिमान् कुर्यात् दोष शान्तये देवालयात् गोष्ठे वा चैत्ये वापि गृहाङ्गणे प्रदेशोन्नत्याधिष्यणे वै विध्वस्ते च स्वर्ण अलङ्कृते भारमात्रं विधान्ये प्रस्थाप्य परिसृत्य च मध्ये विलिख्य कमलं तथा दिक्षु विलिख्य वै तन्तुना वेष्टितं कुम्भं नवगुग्गुलुदूपितं मध्ये स्थाप्ये महाकुम्भं तथा दिक्षुपि विन्यसे सनालामृतकूटादीन् कलशांश्च तथाष्टो पूरेण मंत्रपूतेन पंचद्रव्ययुतेन हि प्रक्षिपेन रत्नानि नीलादीन् क्रमशस्तथा कर्मज्ञं च सपत्नीकमाचार्यं वरेत बुधा स्वर्ण प्रतिमां विष्णोः इंद्रादीनां च निक्षिपेत् सशिरस्के मध्यकुम्भे विष्णुम् आवहे पूजेत् प्रागादिषु यथा मन्त्रम् इंद्रादीन् क्रमशो यजेत् तत्नाम्ना चतुर्थ्या च नमो अन्तेन यथाक्रमम् आवनादिकं सर्वम् आचरणे कारयेत् आचार्य ऋत्विजा सार्धं तत्र मन्त्रान् प्रजपेत् शतम् कुम्भस्य पश्चिमे भागे जपान्ते होमम् आचरेत् कोटिं लक्षं सहस्रं वा शतमष्टोत्तरं बुधा एकाहं वा नवाहं वा तथा मण्डले वा यथा योग्यं प्रकुर्वीत् कालदेशानुसारता शमी होमश्च शान्त्यर्थे वृत्त्यर्थे च पलाशकम् समिद्धनार्जे कई द्रव्यै नाम्ना मंत्रेण बाहुनेत् प्रारम्भे यत् कृतं द्रव्यं तत्क्रियान्तं समाचरेत् पुण्याहं वाचित्वान्ते तथा सम्प्रोक्ष्य ज्वलै ब्राह्मणान् भोजयेत् पश्चात् वदाहुति संख्यया आश्चर्यश्च अविश्यासि ऋत्विजज्ञश्च भवेत् बुधा आदित्यादीन् ग्रहाणीष्ट्वा सर्वहोमांसे हैवी ऋत्विकेभ्यो दक्षिणानां दद्यात् नवरत्नं यथाक्रमम् 10 दानं तथा कुर्यात् भूरिदानं तथा परम् बालानाम् उपनीतानां गृहीणां वनिनां धनं कन्यानां च सभ्रतभक्तॄणां विद्वानां तथा परम् तन्त्रोपकरणं सर्वमाचार्याय निवेदयेत् उत्पातानां च मारिणां दुःखस्वामी यमास्मृता तस्माद्यमस्य प्रीत्यर्थं कालदानं प्रदापयेत् शतनिष्केण वा कुर्यात् 10 निष्केण वा पुनः पाशाङ्कुश जद्धरं कालं कुर्यात् पुरुषरूपिणं स्वर्ण प्रतिमादानं कुर्यात् दक्षिणया सह तिलदानं तथा कुर्यात् पुण्यायुष्य प्रसिद्धये आज्यावेक्षणदानं च कुर्यात् व्याधि निर्वर्ते सहस्रं भोजयेत् विप्रान् दरिद्रा शतमेव वित्ताभावे दरिद्रस्तु यथाशक्ति समाचरेत् भैरवस्य महापूजां कुर्यात् भूतादिशान्तये महाभिषेकं नैवेद्यं शिवस्यान्ते तु कारयेत् ब्राह्मणान् भोजयेत् पश्चात् भूरि भोजन रूपता एवं कृतेन यज्ञेन दोष शान्तिं वाप्नुयात् शान्ति यज्ञम् इमं कुर्यात् वर्षे तु फाल्गुने तु दर्शनादौ सद्यो वै मासमात्रे समाचरेत् महापापादि संप्राप्तौ कुर्यात् भैरव पूजनम् महाव्याधि समुत्पत्तौ संकल्पं पुनाचरेत् सर्वाभावे दरिद्रस्तु दीपदानं यथाचरेत् तदपि शक्ता स्नानत्वा वै यत्किञ्चित् दानम् आचरेत्
दिवाकरं नमस्य कुर्यान् मन्त्रेण स्तोत्रं शतं सहस्रं युतं लक्षं कोटिं वा कारयेत् बुधा नमस्कारात्मयज्ञेन तुष्टः स्युः सर्वदेवताः त्वत्स्वरूपे अर्पिता बुद्धिर्ना ते शून्ये च रोचते या च अस्मत् या च अस्ति अस्मत् हन्तेति त्वयि दृष्टे विवर्जिता नम्रो अयं हि स्वदेहेन भो महान् त्वमसि प्रभु न शून्यो मत्स्वरूपो वै तव दासोऽस्मि साम्प्रतम् यथा योग्यं स्वात्मयज्ञं नमस्कारं प्रकल्पये अथात्र शिव नैवेद्यं दत्वा ताम्बूलम् आहरेत् शिव प्रदक्षिणं कुर्यात् स्वयं अष्टोत्तरं शतं सहस्रं युतं लक्षं कोटिम् अन्येन कारयेत् शिव प्रदक्षिणात् सर्वं पातकं नश्यति क्षणात् दुःखस्य मूलं व्याधेर्मूलं हि पातकं धर्मेण वि पापानां पनओदनम् ईरितम् शिवोद्देश्य कृतो धर्मा क्षमा पाप विनोदनी अध्यक्षं शिव धर्मेषु प्रदक्षिणम् इतीरितम् क्रियया च रूपं हि प्रणवं तु प्रदक्षिणम् जननं मरणं द्वन्द्वं मायाचक्रम् इतीरितम् शिवस्य मायाचक्रे हि बलिपीठं तद् उच्यते बलिपीठं समारभ्य प्रदक्षिणाक्रमेण वै पदे पदान्तरं गत्वा बलिपीठं समाविशत् नमस्कारं तथा कुर्यात् प्रदक्षिणम् इतीरितम् निर्गमाच जननं प्राप्तं नमस्त्वात्म समर्पणम् जननं मरणं द्वन्द्वं शिव माया समर्पितम् शिव मायार्पितद्वन्द्वो न पुनस्त्वा आत्मभाग भवेत् यावदेहं क्रियाधीना सा जीवो बद्धा उच्यते देहत्रयवशीकारे मोक्ष इति उच्यते बुद्धे माया चक्र प्रणेता हि शिवा परम कारणम् शिव मायार्पितद्वन्द्वं शिवस्तु परमार्चिति शिवेन कल्पितं द्वन्द्वं तस्मिन्नेव समर्पयेत् शिवस्याति प्रियं विद्यात् प्रदक्षिणां नमो बुद्ध्या प्रदक्षिण नमस्कारा शिवस्य परमात्मना षोडशैरुपचारैश्च कृता पूजा फलप्रदा प्रदक्षिणा विनाश्यं हि पातकं नास्ति भूतले तस्मात् प्रदक्षिणेन सर्व पापं विनाशये शिव पूजा परो मौनि सत्यादि गुण संयुता क्रिया तपो जप ज्ञान ध्यानेषु एकम् आचरेत् ऐश्वर्यं दिव्यदेहश्च ज्ञानम् अज्ञानं संशया शिव सान्निध्यम् इत्येतत् क्रियाधीनं फलं भवेत् करणेन फलं याति तं सा परिहाप्नात् जन्मना परिमार्जित्वात् बाध्यत्वज्ञ बुद्धया जनितानिव यथा देशं यथा कालं यथा देहं यथा धनं यथा योग्यं कुर्वीत क्रियाधीन शिव भक्तिमान न्यायार्जित सुवित्तेन वसेत प्रज्ञा शिव स्थले जीव हिंसादि रहितमति क्लेश विवर्जितम् पंचाक्षरेण जप्तं च तोयमन्नं विदुः सुखम् अथवा होद्रसे भिक्षानं ज्ञानदं भवेत् शिव भक्तस्य भिक्षानं शिव भक्ति विवर्धनम् शंभु सत्रमिति प्राहु भिक्षानं शिव योगिना येन केनापि उपायेन यत्र कुत्रापि भूतले शुद्धान् भुक्त सदा मुनि रहस्यं न प्रकाशेतु भक्तानां शिव माहात्म्यमेव हि रहस्यं शिव मंत्रस्य शिवो जानति न परा शिव भक्तो वसेत् नित्यं शिवलिंगं समाश्रिता स्थाणुलिंगाश्रयणेव शिव स्थाणुलिंगाश्रयणेव स्थाणुर्भवति भूसुरा पूजया चरलिंगस्य क्रमान् मुक्तो भवेत् ध्रुवम् सर्वमुक्तं समासेन
साध्य साधनम उत्तमम व्यासेन यत् पुरा प्रोक्तम यच्छ्रुतं हि मया पुरा भद्रमस्तु हि भोस्माकं शिव भक्ति जडास्तु सा या इमं पठेद्यायं या शृणोति नरः सदा शिव ज्ञानं सा लभते शिवस्य कृपया बुधा इति श्री शिव महापुराणे प्रथमाया विद्वेषर संहितायां शिवलिंगम महात्म्यम वर्णनम नाम अष्टादशो अध्याय। ओम नमः शिवाय। शिवजी सदा सहाय। ओम नमः शिवाय। गुरुजी सदा सहाय। जय।